नारायणं परमभवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौरपदं महान्तं गोविन्दयोगीन्द्रमथास्य शिष्यम् श्रीशङ्कराचार्यमथास्य पद्मपादं च हस्तामलकं च शिष्यम् तं तोतकं वार्तिककारमन्यात् अस्मद्गुरुसन्ततमानतोऽस्मि सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरम् तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। गुरुब्रह्मा गुरुर्विष्णुर्गुरुदेवो महेश्वरा गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। पाणिनि व्याकरण अष्टाध्यायी श्री गणेशाय नमः। श्री सरस्वत्यै नमः। श्री गुरुभ्यो नमः। अथ तृतीयाध्यायस्य प्रथमः पादः प्रत्ययः परश्च आद्योदात्तश्च अनुदात्तौ सुप्तितौ गुप्तिकिदभ्यः सन् मान वद दान शान्यो दीर्घच्छाभ्यासस्य धातुः कर्मणः समानकर्तृकालिक्षायां वा सुप आत्मनः कैश् काम्यश्च उपमानादाचारे कर्तुः चं सलोपश्च वृषादिभ्यो भूवत्विः लोपश्च हलः लोहितादिदाभ्यः क्यश् कष्ठाय क्रमणे कर्मणो रोमन्ततपोभ्यां वर्तिचरोः वाष्प उष्मभ्याम् उद्वने शब्द वैर कलह अभ्र कण्व मेघेभ्यः करणे सुखादिभ्यः कर्तृवेदनायां नमो वरिवश्चित्रंग पुश्च भान्द चुरार निंग मुंद मिश्र श्लक्ष्ण लवण व्रत वस्त्र हल कर कृत तुष्टेभ्यो नित्य धातोरेकाचो हलादिः क्रियास्वविहारेयंग नित्यं कौटिल्ये गतौ लूप सद चर जप जब दह दश ग्रीभ्यो भावगर्हायां सत्याप पाश रूप वीणा तूल श्लोक सेना रोम त्वच वर्म वर्ण चूर्ण चुरादिभ्यो नित्य हेतुमती च कण्वादिभ्यो यक गुपु धूप विश्चिप लीपनिभ्यः आयः ऋतेः इयङ्ग कमेर् निङ्ग आयादय आरुधातुके वा सनाद्यन्ता धातवः तथासि ढ्लिढ्लितोः सिप् बहुलं लेति कास् प्रत्ययादाम् अमन्त्रे लिति इजादेश्च गुरुमतो अनृच्छः दयायासश्च उष वीद जाग्रेभ्यो अन्यतरस्यां विधिं व्रीहुवां श्लुवश्च क्रियः चानुप्रयुज्यते लिति विडाङ्ग कुर्वन्तु इति अन्यतरस्याम् अभ्युत्सादयां प्रजनयां चितयां रमयामकः पावयाङ्ग क्रियात् विरामक्रन्दिति छन्दसि स्ली लुङि स्लेहेसि च चलः इगुपदा गणितः क्षोः कृश आलिङ्गने न दृशः निश्री दृश्रुभ्यः कर्तरि चङ्ग विभाषाध्येत् शोहोः कुटे छन्दसि नो नयति ध्वनयति इलयति अर्दयतेभ्यः अस्ति वर्ति ख्यातिभ्यो अङ्ग लिपि सिति वश्च आत्मनेपदेषु अन्यतरस्यां पुषादि द्युतादि लिटितः परस्मैपदेषु
सर्ति शास्तिरितिभ्यश्च इरितो वा गिरिस्तम्भु सृचु मृचु मृचु घृञ्चु षिभ्यश्च क्रीं ह्री ध्री ऋषिभ्यश्छन्दसि चिन् ते पदः दीप जन बुध पूरि तायि प्यायिभ्यो अन्यतरस्याम् अचः कर्मकर्तरि दुहुश्च न रुधः तपो अनुतापे च चिन् भावक्रमणोः सारधातुके यक कर्तरि शप दिवादिभ्य शन वा भ्राश लाश भ्रमु क्लमु क्लमु त्रसि त्रुटि लशः यसे अनुपसर्गात् संज्ञकश्च स्वादिभ्यः श्नुः श्वः श्री च अक्षो अन्यतरस्यम् तनुकर्णे तक्षः तुदादिभ्यः शः यदादिभ्यः शन तनादिक्रिम्भ्यः ऊः धिन्वी क्रिम्भ्यो र च क्रियादिभ्यः श्ना स्तम्भु स्तुम्भु स्कम्भु स्कुम्भु स्क्वैभ्यः श्नुश्च हनः श्नः शानच्छौ छन्दसि शाय जपि व्यत्ययो बहुलम् लिङ्ग्याशिषि अङ्ग कर्मवत् कर्मणा तुल्यक्रियः तपस्तपः कर्मकस्यैव न दुःस्नुनमा यक्षिणौ कृषिरजोः प्राचांस्यन् परस्मैपदं च धातोः तत्रोपपदं सप्तमी स्थं खिदतिङ् वा असरूपो अस्त्रियां कृत्याः तव्यत्तव्यानि यरः अचोयत पोरदुपधात् सखी सहोश्च गद मद चर यमश्च अनुपसर्गे अवध्य पन्य वर्यागर्य परितव्य अनिरोधेषु वह्यं करणम् अर्यः स्वामी वैश्ययोः उपसर्या काल्या प्रजने अजर्य संगतम् वदः सुपीक्यश्च भुवो भावे अनस्तच एति श्रुसा स्वीद्रीजुषः क्यप रघुपदाच्च अद्रिपितृतेः इच् खनः वयो असंज्ञायां वृजेर्विभाषा राजसूर्य सूर्य वृषोद्य ऋच कुप्य पुष्टपच्च अव्यस्थाः विद्योद्यौ नर्ते पुष्यसिद्ध्यौ नक्षत्रे विपुय विनिय जित्या मुञ्जकल्कहरीषु प्रत्यपिभ्यां ग्रहेः पत् स्वैरिभाया पक्षेषु च विभाषा क्रीव्रीशोः युग्यं च पत्रे अमावस्या अन्यतरस्यां छन्दसि निष्टर्क्य दिवहूय प्रणीय उन्नीय उच्छिष्य मर्य स्तर्याध्वर्य खन्य खान्य देवयज्ञा अपृच्छ प्रतिशिव्य ब्रह्मवाद्य भाव्य स्थाव्य उपचार्य प्रियदानि लहनोन्यत ओरावश्यके आसु युवपि लपि लपि त्रपि चमश्च अनायो अनित्ये प्राणायो असम्मतौ पाय्य सानाय धाय्यामान हविरिवास सानिधेनिषु क्रतौ कुन्दकाय संचायौ अग्नौ परिचर्य उपचार्य समयाः चिन्ताग्निचित्ते च नूलकृचौ नन्दिग्रही पचादिभ्योऽल्युनिनि अचः इगुपदन्याप्रि चिरः कः आतश्चोपसर्गे पाग्राद्माध्येत् दृशः शः अनुपसर्गाल् लिम्न विन्द धारि पारि वेदि उदेति चेति साति साहिभ्यश्च ददाति ददात्योर्विभाषा ज्वलितिकसन्तभ्यो नः शार्वद आसु संश्रु अतिन अवसावः लीह श्लीष स्वसश्च दुन्योर्नुपसर्गे विभाषा गृहः गेहे कः शिल्पिनी शुनोन् गस्थकन्
न्युट् च हश्च व्रीहि कालयोः प्रीस्त्रील्वः समभ्यारे वुन् आशिषि च इति तृतीयाध्यायस्य प्रथमः पादः। अत तृतीयाध्यायस्य द्वितीयः पादः। कर्मणि अन्न भावामश्च आतो अनुपसर्गेकः सुपेस्तः तुन्दशोकयोः परिमृजापनुदोः प्रेदान्यः समीक्षः गापहोष्टक हरतेः अनुद्यमने अच वयसि च आङ्गी ताच्छिल्ये अर्हः स्तम्भ कर्णयोः रमिजपोः शमिधातोः संज्ञायाम् अधिकरणे शेतेः चरेः तः भिक्षासेना आदा एषु च पुरो अग्रतो अग्रेषु सर्तेः पूर्वे कर्तरि क्रियो हेतु ताच्छिल्य अनुलोमेषु दीवा विभानीशा प्रभाभास्कार अन्त अनन्त आदि बहु नान्दी किं लिपि लिबि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जङ्घा वाकु अहन् यत् तद्धनुच् अरुषु कर्मणि भृतौ न शब्द श्लोक कलह गाथा वैर चाटु सूत्र मंत्रपदेषु स्तंभ शकृतोरिन् हरतेः धृतिनाथयोः पशौ हले ग्रही आत्मभरिश्च छन्दसि वन स न राक्षि मथाम् एजेः खच नासिकास्तनयोः मार्येतो नारीमुष्टोश्च विकुले रुचिवहोः वहाभ्रे लिहः परिमाणे पचः मितनखे च विद्वरुषोः तुदः असुर्यललाटयोः दृशितपोः उग्रं पश्च इरं मद पानिन्धमाश्च प्रियवशी वदः खच दिशत्परयोः तातेः वाचि यमो व्रते पुः सर्वयोः दारिसहोः सर्वकूल अभ्रकर्षिषु कषः मेघरीति भयेषु क्रियः क्षेम प्रिय मद्रे अंच आशिते भुवः कर्णभावयोः संज्ञायां भ्रीत्रिव्रीजिदिधारि सहि तपीदमः गमश्च अन्त अत्यन्त अध्व दूर पार सर्व अनन्तेषु रः आशिषि हनः अपेक्लेशतमसोः कुमार शीर्षयोः निमिषि लक्षणे जायापत्योः तप अमनुष्य कर्तृके च शक्तौ हस्ति कपातयोः पानिघ तारघौ शिल्पिनी आद्य सुभग स्थूल फलित नग्न अन्ध प्रियेषु ज्वलतेषु अश्वौ क्रियः कर्णेक्षुन् कर्तरि भुवः खिष्णुच् खूक्नुः ऋषो अन्धके क्विन् ऋत्विक् दर्त्रिक् स्त्रक् दिक् अश्नुक् इञ्जि कुञ्चां च यदादृशु दृशे अनालोचने कञ्च सदसुद्विष द्रुह दुह युज विद विद छिद जीनीय राजि उपसर्गे अपि क्वी भजो मुनिं छन्दसि सह वहश्च कव्यक् पुरुष पुरुषेषु न्योत् हौवे अनन्तः पादं जन सन खन क्रम गमो वित् अदो अनन्ये क्रव्ये च दुह कप् घश्च मन्त्री श्वेतवः उक्स्थसच् पुरोदाशो निन् अवेयजः विजुते छन्दसि आतो मणिक् वनिक् वनिकश्च अन्येभ्यो अपि दृश्यन्ते किच्च स्तः कच सुपि अजातौ निनिहि ताच्छिल्ये कर्तरि कृतमाने
व्रते भलुम् आभीक्ष्णे मनः आत्ममानेघश्च भूते करणे यजः कर्मणि हनः ब्रह्म भ्रूण वृत्रेषु किप् बहुलं छन्दसि सुकर्म पाप मंत्र पुण्येषु क्रियः सोमे श्रियः अग्नौ चः कर्मणि अग्न्याख्यायाम् कर्मणि इनि विक्रियः ऋषिः कलीप राजनि युधि क्रियः सह्ये च सप्तम्यां च निषेधः पंचम्याम् अजतौ उपसर्गे च संज्ञायाम् अनौ कर्मणि अन्येष्वपि दृश्यन्ते निष्ठा सुयजः क्वनि जीर्यतेः अत्रेन् छन्दसि लितः कारज्वा उसुः चः भाषायां सदवस श्रुवः उपयैवान् अनाश्वान् अनुचानश्च लुङ् अनद्यतने लङ् अभिज्ञावचने लित न यदि विभाषा सादांशे परोक्षे लित हसश्वतोः लङ् च प्रश्ने च आसन्नकाले लत्स्मे अपरोक्षे च ननौ पृष्ठप्रतिवचने द्वन्द्वोः विभाषा पुरीलुङ् चास्मे वर्तमाने लतः शक्ति शानचौ अप्रथमा समानाधिकरणे संबोधने च लक्षणयेत्वोः क्रियायाः तौ सत पुंयजोः शानन् ताच्छाल्य वयोवचन शक्तिषु चानश इं धार्यो शक्ति अकृच्छ्रिणी दिशो अमित्रे सुयो यज्ञ संयोगे अर्कः प्रशंसायाम् आक्लिः तच्चिर तद्धर्म तत्साधुकारिषु त्रेन् अलङ्कृय निलाकृय प्रजन उत्पच उन्मदः रुचि अपत्रप वृतु मृदु सहचर इष्ण्योच् नेच्छन्दसि भुवश्च ग्लाजिस्थश्च विष्णोः त्रसि गृजि दृशि क्षितेः क्नोः शमित्यष्टाभ्यो घेनोन् सम्प्रीच अनुरुध आङ्ग्यम आङ्ग्यस परिश्री संश्री च परिदेवी संजय परिक्षिप परिलत परिवद परिदह परिमोह दूष द्विष द्रुह दुह युज आक्रीड विविच त्यज रज भज अतिचर अपचर आमुष आभ्याहनश्च वौकश लस कत्यस्त्रम्भेः अपेचलशः प्रेलपस्वी द्रुमथ वदगसः निन्द हिंस क्लीश खाद विनाश परिक्षिप परिरत परिवादी व्याभाष असूयो वै देवी कृशोः चोपसर्गे चलन शब्दार्थात् अकर्मकात् च अनुदात्तिः च हलादेः जुचङ्ग क्रम्य दन्द्रम्य श्रीघ्रिरि ज्वल सुचलश पत पदः क्रूध मण्डातेभ्य च नयः सुद दीप दीक्षच लश पत पदस्ताभूर्ष हन कन कम श्रीभ्य उकै जल्प भिक्ष कुत्त लुण्ट वृङ्गः शाकन प्रजोहनिः जीदृक्षि वृश्रि इन् त्वम् अव्यम अव्यत परिभू प्रसुभ्यच्च स्पृहि गृहि पति दयि निद्रा तन्द्रा श्रद्धाभ्य आदि च दाभ्येत् सीषद सदोः रुः श्रीघसि अधः स्मरच् भञ्जो भास विदो घुरच् वीदि भीदि छिद्देः कुरकः इन् नज्जि स्वर्तिभ्य क्वरप् गत्वरश्च जागुः उकः यजो जप दशां यङ्गः नमि कम्पिस्मि अजस कम हिंस दीपोरः शनासंस भिक्ष उः विन्दुरिच्छुः क्याच्छन्दसि
आद्रि गम हन जनः किकिनौलिच्च सपितृशोः नजिङ्ग श्रीवन्योः आरुहो व्यः कृक्लुकनौ स्थिस वास पीस कसो वरच यच्छ यङ्कः भ्राज वास धुर्वी धुत्त ऊर्जि प्रीजृगाव स्वः किम् अन्येभ्योऽपि दृश्यन्ते वोः संज्ञा अन्तरयोः विप्रसंयोदः संज्ञायां गः कर्मनिष्ठन दाम नि श स युजस तुटुद सिसि च निहपत दशनः करणे हलसुकरयोः पुवः अल्ति लुधु सुखन सचर इत्रः पुवः संज्ञायां कर्तरि च ऋषिर्देवतयोः इतः कः मति बुद्धि पूजार्थेभ्यश्च इति तृतीयाध्यायस्य द्वितीयः पादः। हरि ओम स्वामीजी।